శ్రీ అచ్చమాంబాయి నమః. ఈరోజు అమ్మవారి యొక్క సన్నిధిలో భక్తుల యొక్క గోత్రనామ అర్చన కార్యక్రమం జరుగుతుంది. ముఖ్యంగా ప్రతి వారము కూడా పూజా కార్యక్రమంలో భాగంగా ఈరోజు ఇంకా కొన్ని పేర్లు రావటం, తద్వారా అమ్మవారి యొక్క అర్చనలో గోత్రనామాలు చెప్పడం జరుగుతుంది. ముఖ్యంగా ఈ కార్యక్రమానికి సహకరిస్తున్నటువంటి భక్తులకు అమ్మవారి యొక్క సంపూర్ణమైనటువంటి అనుగ్రహం ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ, వాళ్ళు చేసేటువంటి వృత్తి, వ్యాపార, వ్యవసాయ అభివృద్ధిలో అన్ని విధాలుగా ముందుకు వెళ్ళి వాళ్ళ యొక్క పిల్లల యొక్క విద్య, ఉద్యోగం సంపూర్ణంగా ఉండాలని, అమ్మవారి యొక్క సంపూర్ణమైన అనుగ్రహం ఉండాలని యొక్క కార్యక్రమం ప్రారంభిస్తున్నాం. ఓం శ్రీ అచ్చమాంబాయి నమః. ఓం గణానాం త్వా గణపతిం భవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆనశృణ్వన్నోతిభిశ్రీరసాదనం శ్రీమన్మహాగణాధిపతయే నమః. ప్రణోదేవీ సరస్వతీ వాచే గర్వాజనేవతి ధీనామమిత్రియవతు శ్రీమహాసరస్వత్యై నమః. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. దేవీం వాచతనయం తదేవాస్తాం విశ్వరూపాః పశవో వదంతే స్థానో మంత్రేశమూర్త్యుర్దుహానాం ధేనుర్వాగస్మాన్ ఉపతిష్ఠదయితో అయం ముహూర్తః శుభముహూర్తో అస్తు. ఆజమ్య ప్రాణానాయమ్య సంకల్ప్య శుభాభ్యాం శుభే శుభనే ముహూర్తే అద్య బ్రహ్మణః ద్విపరార్థే శ్వేతవరః కల్పే वैवस्वतन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य आग्नेये प्रदेशे कृष्णागावेर्योः मध्यप्रदेशे अस्मिन् सज्जमाम्बातल्लिदेवालये दैवसन्निधौ अस्मिन् वर्तमानेन व्यवहारचान्द्रमानेन श्रीप्रभवादि षष्टिसंवत्सराणां मध्ये विश्वावसुनाम संवत्सरे दक्षिणायने हेमन्तऋतौ मार्गशिरमासे कृष्णपक्षे दशम्यां सुदिनौ वासरः वासरस्तुति भानुवासयुक्तायां शुभनक्षत्र शुभयोग शुभकर्ण एवं गुण विशेषणविशिष्टायां शुभदिनौ अस्मिन् श्रीमान् श्रीपदः गोत्रोद्भवस्य नागल्ल गोत्रोद्भवस्य चन्द्रयनामधेयस्य धर्मपत्न्याः रमादेवीनामधेयस्य कुमारस्य नागचन्दनानामधेयस्य भानुलक्ष्मीनामधेयस्य भरतनामधेयस्य सह कुटुम्बानां नागल्ल गोत्रोद्भवस्य नागभूषणनामधेयस्य धर्मपत्न्याः वसन्तानामधेयस्य कुमारस्य नव्यानामधेयस्य भावनानामधेयस्य मातृः जयम्मनामधेयस्य वरलक्ष्मीनामधेयस्य कुटुम्बानां श्रीमान् सिद्धः नादल्ल गोत्रोद्भवस्य नरसिंहनामधेयस्य धर्मपत्न्याः पण्डम्मनामधेयस्य कुमारस्य भास्कररावनामधेयस्य धर्मपत्न्याः श्रीशानामधेयस्य कुमारस्य सिद्धार्थनामधेयस्य तनुषनामधेयस्य कुटुम्बानां श्रीमान् सिद्धः पालिट्ल गोत्रोद्भवस्य योगानन्दनामधेयस्य धर्मपत्न्याः धनलक्ष्मीनामधेयस्य कुमारसह कुटुम्बानां श्रीमान् सिद्धः पालिट्ल गोत्रोद्भवस्य मल्लिकार्जुनरावनामधेयस्य धर्मपत्न्याः पद्मावतीनामधेयस्य कुमारस्य मनोहर चौधरीनामधेयस्य कुटुम्बानां श्रीमान् सिद्धः नादल्ल गोत्रोद्भवस्य चिरमङ्गैनामधेयस्य धर्मपत्न्याः नागलक्ष्मीनामधेयस्य कुमारस्य तिरुपतिनामधेयस्य धर्मपत्न्याः सुभद्रादेवीनामधेयस्य कुमारस्य वेङ्कटनिखिलनामधेयस्य सुप्रजानामधेयस्य वेङ्कटेश्वरनामधेयस्य धर्मपत्न्याः नागराज्यनामधेयस्य कुमारस्य वेङ्कटशिरीषानामधेयस्य वेङ्कटभरद्वाजनामधेयस्य श्रीनिवासनामधेयस्य धर्मपत्न्याः कवितानामधेयस्य कुमारस्य वेङ्कटराजश्रीनामधेयस्य वेङ्कटेश्वरनामधेयस्य कुटुम्बानां श्रीमान् सिद्धः प्याराद गोत्रोद्भवस्य श्रीनिवासनामधेयस्य धर्मपत्न्याः रमणनामधेयस्य कुमारस्य वेङ्कटनामधेयस्य धर्मपत्न्याः शुभाश्रीनामधेयस्य कुमारस्य वेङ्कट विनेश चौधरीनामधेयस्य वेङ्कट नैनिका चौधरीनामधेयस्य रमेशनामधेयस्य धर्मपत्न्याः चन्द्रिकानामधेयस्य कुमारस्य वेङ्कट आज्यानामधेयस्य सा कुटुम्बानां श्रीमान् सिद्धः कुद्यट्ल गोत्रोद्भवस्य वेङ्कयनामधेयस्य धर्मपत्न्याः रमणम्मनामधेयस्य कुमारस्य वेङ्कयनामधेयस्य वेङ्कटस्रवन्तीनामधेयस्य वेङ्कट चैत्र वेङ्गमाम्बा नामधेयस्य वेङ्कटरोहितचौधरीनामधेयस्य सा कुटुम्बानां श्रीमान् सिद्धः पशुनिल गोत्रोद्भवस्य नरसिंहरावनामधेयस्य धर्मपत्न्याः पण्डम्मनामधेयस्य कुमारस्य मधुसूदनरावनामधेयस्य धर्मपत्न्याः माधवीनामधेयस्य कुमारस्य श्रीतनयचौधरीनामधेयस्य वेङ्कटदक्षिणानामधेयस्य कुटुम्बानां साकुटुम्बानाम् अस्मिन् महेन्द्रनामधेयस्य
धर्मपत्न्या मानसानामधेयस्य अखिलनामधेयस्य नितेशनामधेयस्य चैतन्यनामधेयस्य साकुटुम्बानां श्रीमान् सपदनादिलगोत्रभोक्त्या त्रिपालनामधेयस्य धर्मपत्न्याः लक्ष्मीप्रसन्नामधेयस्य दिव्यश्रीनामधेयस्य योगिदास्नेहनामधेयस्य साकुटुम्बानां नादिलगोत्रभोक्त्या यदुकुलेनामधेयस्य धर्मपत्न्याः गङ्गमनामधेयस्य कुमारस्य तिरुपतयनामधेयस्य दीप्तिनामधेयस्य लक्ष्मीप्रणितिनामधेयस्य वेंकट नेहानामधेयस्य साकुटुम्बानां श्रीमान् बसवनेलगोत्रभोक्त्या प्रसादनामधेयस्य धर्मपत्न्याः तिरुपतमनामधेयस्य कुमारस्य राजेन्द्रनामधेयस्य किरणमयीनामधेयस्य वेंकट ईशिकानामधेयस्य वेंकट प्रतीक्षानामधेयस्य वेंकट यशवन्तनायनामधेयस्य साकुटुम्बानां श्रीमान् मारेट्लगोत्रभोक्त्या मालकोण्डरायनामधेयस्य धर्मपत्न्याः विजयलक्ष्मीनामधेयस्य कुमारस्य नवीन चौधरीनामधेयस्य अभिराम चौधरीनामधेयस्य मातृतिरुपतमनामधेयस्य माधवरावनामधेयस्य धर्मपत्न्याः नन्दिनीनामधेयस्य वेंकट नितेशनामधेयस्य वेंकट चैतन्यनामधेयस्य सहकुटुम्बानां श्रीमान् संक्रालगोत्रभोक्त्या वेंकटेश्वरनामधेयस्य धर्मपत्न्याः प्रमीलानामधेयस्य कुमारस्य वेंकट बाबुनामधेयस्य वसन्तलक्ष्मीनामधेयस्य स्वातिनामधेयस्य सहकुटुम्बानां नादेलगोत्रभोक्त्या माल्यादिनामधेयस्य धर्मपत्न्याः विजयमनामधेयस्य कुमारस्य मत्स्येन्द्रबाबुनामधेयस्य दीप्तिनामधेयस्य मोन्मितानामधेयस्य सहकुटुम्बानां श्रीमान् मुद्दलगोत्रभोक्त्या मधुसूदननामधेयस्य धर्मपत्न्याः सौम्यानामधेयस्य कुमारस्य मनोतन्विकनामधेयस्य लक्ष्मीकृतिकानामधेयस्य मुरलीमोहनरावनामधेयस्य धर्मपत्न्याः अनुषानामधेयस्य कुमारस्य मणिचन्द्रनामधेयस्य कृष्णचैतन्यनामधेयस्य मातुः जयम्मनामधेयस्य कुटुम्बानां श्रीमान् नादेलगोत्रभोक्त्या नागेश्वरनामधेयस्य धर्मपत्न्याः रमादेवीनामधेयस्य नितिनकुमारनामधेयस्य भवानामधेयस्य सुब्बम्मनामधेयस्य कुटुम्बानां श्रीमान् नादेलगोत्रभोक्त्या वेंकटेश्वरनामधेयस्य धर्मपत्न्याः अनुषानामधेयस्य वेंकट अनुषानामधेयस्य नवदीपनामधेयस्य नवनीतनामधेयस्य नवन्तनामधेयस्य वेंकय्यनामधेयस्य कुटुम्बानां श्रीमान् पगिडिपालगोत्रभोक्त्या नागेश्वरनामधेयस्य धर्मपत्न्याः धनलक्ष्मीनामधेयस्य कुमारस्य नागरेवन्तनामधेयस्य कार्तीकनामधेयस्य नागेन्द्रनामधेयस्य सुनीतानामधेयस्य कुमारस्य नागवरुणनामधेयस्य नन्यश्रीनामधेयस्य माल्यादिनामधेयस्य सहकुटुम्बानां तम्बलगोत्रभोक्त्या हरिकृष्णनामधेयस्य धर्मपत्न्याः शैलजानामधेयस्य कुमारस्य वेंकटशिवरामकृष्णनामधेयस्य अंकितकृष्णनामधेयस्य सहकुटुम्बानां श्रीमान् पेराळगोत्रभोक्त्या नागैनामधेयस्य धर्मपत्न्याः सुब्बम्मनामधेयस्य कुमारस्य नरसिंहरावनामधेयस्य धर्मपत्न्याः मौनिकानामधेयस्य हनीन्द्रलक्ष्मीनामधेयस्य हर्षवर्धननामधेयस्य मल्लिकार्जुननामधेयस्य धर्मपत्न्याः रत्नमनामधेयस्य कुमारस्य नागज्योतिनामधेयस्य दीप्तिनामधेयस्य सन्दीपनामधेयस्य कुटुम्बानां श्रीमान् नादेलगोत्रभोक्त्या बसवय्यनामधेयस्य धर्मपत्न्याः कान्तम्मनामधेयस्य कुमारस्य चुंचुनायनामधेयस्य चुंचुनायनामधेयस्य नागमल्लेश्वरनामधेयस्य नवीन नव्यानामधेयस्य सहकुटुम्बानां श्रीमान् पेराळगोत्रभोक्त्या नरसिंहनामधेयस्य धर्मपत्न्याः अनुराधानामधेयस्य कुमारस्य ममतानामधेयस्य माधवीनामधेयस्य कुमारस्य महेशनामधेयस्य धर्मपत्न्याः सुरेखानामधेयस्य कुमारस्य नितिन्नामधेयस्य मनोजनामधेयस्य मालकोण्डयनामधेयस्य सहकुटुम्बानां श्रीमान् भीमगोत्रभोक्त्या वेंकट सुब्बारावनामधेयस्य धर्मपत्न्याः कल्याणनामधेयस्य कुमारस्य चन्द्रमौळीनामधेयस्य काव्यानामधेयस्य साई चैतन्यनामधेयस्य सहकुटुम्बानां श्रीमान् उर्मिलगोत्रभोक्त्या वेंकटेश्वरनामधेयस्य धर्मपत्न्याः नागलक्ष्मीनामधेयस्य कुमारस्य नरेशनामधेयस्य राजेश्वरीनामधेयस्य लक्ष्मी शिविकानामधेयस्य सहकुटुम्बानां श्रीमान् हनुमलगोत्रभोक्त्या श्रीनिवासनामधेयस्य धर्मपत्न्याः महालक्ष्मीनामधेयस्य कुमारस्य अमूल्यनामधेयस्य हेमन्तनामधेयस्य सहकुटुम्बानां कुमारस्य वेंकटकृष्णनामधेयस्य नागेश्वरनामधेयस्य सुप्रजानामधेयस्य हेमन्तनामधेयस्य रावणनामधेयस्य सहकुटुम्बानां श्रीमान् नादेलगोत्रभोक्त्या चंद्रनामधेयस्य धर्मपत्न्याः नागलक्ष्मीनामधेयस्य कुमारस्य भानुतेजनामधेयस्य लावण्यनामधेयस्य सहकुटुम्बानां श्रीमान् टेंगटिगोत्रोद्भवस्य विजयबाबुनामधेयस्य धर्मपत्न्याः उषारनामधेयस्य कुमारस्य राकेशनामधेयस्य धर्मपत्न्याः अमरवाणीनामधेयस्य कुमारस्य अंजलिनामधेयस्य सहकुटुम्बानां श्रीमान् कोट्यावयगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य धर्मपत्न्याः लक्ष्मी विजयकुमारीनामधेयस्य कुमारस्य मधुसूदनरावनामधेयस्य धर्मपत्न्याः अश्विनीनामधेयस्य कुमारस्य अभिरामनामधेयस्य आदित्यारामनामधेयस्य सहकुटुम्बानां श्रीमान् वेलुपुरगोत्रभोक्त्या माल्यादिनामधेयस्य धर्मपत्न्याः सरोजिनीनामधेयस्य कुमारस्य मधुसूदनरावनामधेयस्य अलेख्यनामधेयस्य
लक्ष्मी प्रद्युम्न नाम देश्य आदित्य श्री प्रज्ञा नाम देश्य साकुटुंबानां श्रीमान वेलुपुल गोत्र भूष्य मधुसूदन राव नाम देश्य धर्मपत्न्याः सौभाग्यलक्ष्मी नाम देश्य अश्वकुमारी कुमारस्य ऋषि नाम देश्य लास्य नाम देश्य साकुटुंबानां वेलुपुल गोत्र भूष्य वेंकटनारायण नाम देश्य धर्मपत्न्या पद्मावती नाम देश्य कुमारी कुमारस्य रवितेज नाम देश्य श्रीहर्ष नाम देश्य जशवंत नाम देश्य साकुटुंबानां श्रीमान पावेट्ल गोत्र भूष्य नरसिंह नाम देश्य धर्मपत्न्या रावण नाम देश्य कुमारी कुमारस्य महेश नाम देश्य कुमारी नाम देश्य दीक्षिता नाम देश्य निखिल नाम देश्य कुमारस्य चिरंजीवी नाम देश्य नागवे नाम देश्य आद्या नाम देश्य यशवंत नाम देश्य साकुटुंबानां श्रीमान वेलुपुल गोत्र भूष्य कोंडय नाम देश्य धर्मपत्न्याः वेंकट पद्मजा नाम देश्य नाग वेंकट प्रवीण नाम देश्य लक्ष्मी कार्तिक नाम देश्य साकुटुंबानां वेलुपुल गोत्र भूष्य प्रसादराव नाम देश्य धर्मपत्न्याः धनलक्ष्मी नाम देश्य कुमारी कुमारस्य मुरली वेंकट साई संदीप नाम देश्य दिलीप नाम देश्य साकुटुंबानां श्रीमान रेचर्ल गोत्र भूष्य वेंकटेश्वर नाम देश्य धर्मपत्न्या वेंकटरमणी नाम देश्य कुमारस्य राजेश नाम देश्य धर्मपत्न्या लक्ष्मी नाम देश्य कुमारी कुमारस्य निशांत नाम देश्य श्रीकर साई नाम देश्य निशांक श्रीकर साई नाम देश्य सतीश नाम देश्य पूर्णिमा नाम देश्य वर्षा नाम देश्य दर्शन नाम देश्य साकुटुंबानां श्रीमान रेचर्ल गोत्र भूष्य राजा नाम देश्य धर्मपत्न्या नीलिमा नाम देश्य कुमारी कुमारस्य सुतिका नाम देश्य शारिका नाम देश्य स्रवंतिका नाम देश्य साकुटुंबानां श्रीमान मुसलूर गोत्र वेंकट सत्यनारायण नाम देश्य धर्मपत्न्या नाय विनोद नाम देश्य कुमारी कुमार शैलजा नाम देश्य सात्विका नाम देश्य रामुल नाम देश्य साकुटुंबानां श्रीमान मुसलूर गोत्र भूष्य वेंकटनारायण नाम देश्य धर्मपत्न्याः राज्यलक्ष्मी नाम देश्य कुमारी कुमारस्य रीतम्मी नाम देश्य नित्युन नाम देश्य चंद्रमा नाम देश्य साकुटुंबानां श्रीमान कोनोल गोत्र भूष्य दुर्गाराव नाम देश्य धर्मपत्न्याः कनक दुर्गा भवानी नाम देश्य कुमारी कुमारस्य श्रियं देवी जनार्दन नाम देश्य श्वेतन दुर्गा मल्लेश्वर नाम देश्य साकुटुंबानां श्रीमान रेचर्ल गोत्र भूष्य लक्ष्मी नरसिंहमूर्ति नाम देश्य धर्मपत्न्याः मंजुकुमारी नाम देश्य कुमारी कुमारस्य कुसुम कुमार नाम देश्य शकुंतला नाम प्रभावती नाम देश्य साकुटुंबानां श्रीमान हिरकल गोत्र भूष्य गोविंद नाम देश्य धर्मपत्न्याः चिरवेंकटम लक्ष्मण नाम देश्य कुमारस्य चिरमाधव राव नाम देश्य हरितम नाम देश्य मोहित कुमार नाम देश्य अमुषिता नाम देश्य मोक्षज्ञ नाम देश्य साकुटुंबानां श्रीमान कोगनोल गोत्र भूष्य हरतय नाम देश्य धर्मपत्न्याः गोविंद नाम देश्य कुमारी कुमारस्य हरिबाबु नाम देश्य अमला नाम देश्य पाल्गुन हरि नाम देश्य रतय नाम देश्य साकुटुंबानां तोटपल्ली गोत्र भूष्य कोंडय चौधरी नाम देश्य धर्मपत्न्याः शारदा नाम देश्य कुमारी कुमारस्य अर्चित साई नाम देश्य साकुटुंबानां तोटपल्ली गोत्र भूष्य कोंडय चौधरी नाम देश्य धर्मपत्न्याः श्रीलक्ष्मी नाम देश्य कुमारी कुमारस्य आदित्य नाम देश्य गायत्री नाम देश्य वेंकट नाम देश्य साकुटुंबानां श्रीमान पालवेणि गोत्र भूष्य पेंचलय नाम देश्य धर्मपत्न्याः आदिलक्ष्मी नाम देश्य कुमारी कुमारस्य मल्लिकार्जुन नाम देश्य विजय दुर्गा नाम देश्य महेश नाम देश्य साकुटुंबानां श्रीमान उपुरेल गोत्र भूष्य पेदवेंगय नाम देश्य धर्मपत्न्याः रावण नाम देश्य कुमारी कुमारस्य अनिल कुमार नाम देश्य अभिवर्धन नाम देश्य साकुटुंबानां श्रीमान कुमारस्य अखिल नाम देश्य रेहनवी नाम देश्य पुलम नाम देश्य साकुटुंबानां श्रीमान कावाड़ गोत्र भूष्य माल्याद्रि नाम देश्य धर्मपत्न्याः रत्नम नाम देश्य कुमारी कुमारस्य कृष्णय नाम देश्य धर्मपत्न्याः लक्ष्मीदेवी नाम देश्य गीता नाम देश्य रूपा नाम देश्य साकुटुंबानां श्रीमान करपर्ति गोत्र भूष्य वेंकटेश्वर नाम देश्य धर्मपत्न्याः नागेश्वरम नाम देश्य कुमारी कुमारस्य वेंकट नाम देश्य माधवी नाम देश्य अशकुमारी कुमारस्य विष्णु नाम देश्य पूर्णिमा नाम देश्य साकुटुंबानां क्षेमस्थैर्धैर्य विजयभाग्यारोग्यैश्वर्याभूत्यर्थं धर्मार्थकामि मोक्षचिरविनवनपुर्यादहित्यर्थं मनोवाञ्छावरहित्यर्थं यजमानस्य वृत्ति व्यापाराभिवृद्ध्यर्थं से यजमाम्बा तले निरन्तरं सम्पूर्ण अनुग्रह कृपाकटाक्षवरहित्यर्थं अस्मिन् ये ग्रहाः हरिष्ठस्थानेषु स्थितां तेषां ग्रहाणाम् अत्यन्त अनुकूल्यतावरहित्यर्थं यजमाम्बा तले ध्यानावाहनादि षोडशोपचार पूजां च करिष्ये।